श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। ह्यः अस्माभिः प्रतिकर्म व्यवस्थायाः विषये पठनम् आरब्धम् आसीत्। अविद्यायाः स्वरूपम् आदौ निरूप्यमाणम् आसीत्। अविद्या परिच्छिन्ना वर्तते इति। प्रायः ओपन फॉर ऑल नास्ति, अतः क्लेशः जायमानः अस्ति। वेटिंग मध्ये सन्ति बहवः। ओपन फॉर ऑल क्रियतां कृपया। पुनः कथयामि। इयं या अविद्या वर्तते सा अविद्या परिच्छिन्ना अस्ति। परिच्छिन्ना कुतः? दृश्यत्वात्, जडत्वात्, विनाशत्वात् इति हेतवः तत्र प्रदर्शिताः। अनिर्वचनीयत्वेन विचारा सह इयम् अविद्या। अस्याः अविद्यायाः शक्तिद्वयं वर्तते, आवरणशक्तिः, विक्षेपशक्तिः इति। एतादृश शक्तिद्वयवती अविद्या सर्वगतं चिदात्मानम् आवृणोति, व्यापकं चिदात्मानम् आवृणोति इत्येतत् दृष्टम्। तत्र दृष्टान्तः अपि प्रदर्शितः। यथा अंगुलिः नयन सन्निहिता अनेकयोजन विस्तीर्णं सूर्यमण्डलम् आवृणोति, अनेन एव प्रकारेण अज्ञानं परिच्छिन्नम् अपरिच्छिन्नम् आत्मानम् आवृणोति इति। ततः अनन्तरं विचारः आरब्धः आसीत्। पुनः पंक्तिं कथयित्वा एव अर्थकथनं करोमि। तत्र चक्षुषः एव आवरणे अंगुलेः अपि अभानप्रसंगात् अधिष्ठानावरणम् अंतरेण विक्षेपानुपपत्तेश्च इति। कश्चित् एवं शंकते, अंगुलिः सूर्यमण्डलस्य आवरणं करोति इति कुतः कल्पनीयम्? चक्षुषः एव आवरणं करोति इति कल्प्यताम्। किमर्थम् इत्युक्ते लोके लघु पदार्थः ततोपि बृहत् बृहत् पदार्थेन आव्रियते इति दृष्टम् अस्ति। परिच्छिन्नम् अज्ञानम् अपरिच्छिन्नम् आत्मानम् आवृणोति इति, अथवा लघ्वी अंगुली बृहत्तमं सूर्यम् आवृणोति इति कल्पनं न युक्तम् इति आक्षेपं करोति। तत्र समाधानम् एवं वक्तव्यम्। यदि चक्षुषः एव आवरणं स्यात्, सूर्यस्य आवरणं न स्यात्, तर्हि अंगुलेः अपि भानं नैव स्यात्। यतः चक्षुषः आवरणं जातमस्ति। चक्षुषः आवरणं जातं चेत् चक्षुः कमपि पदार्थं ग्रहीतुं न शक्नोति। तथा च चक्षुषा अंगुलेः अपि ग्रहणं नैव स्यात् इति आक्षेपः। अतः अवश्यं अंगुल्या सूर्यमण्डलस्य एव आवरणं भवति इति स्वीकर्तव्यं भवति। एतावदेव न, अग्रे कथयन्ति अधिष्ठानावरणम् अंतरेण विक्षेपानुपपत्तेश्च इति। अधिष्ठानस्य आवरणं कर्तव्यं, तदानीम् एव विक्षेपः भवितुमर्हति इति पंक्तेः अर्थः। कः अभिप्रायः? शुक्तिः शुक्तौ कश्चन रजतं पश्यति। कदा रजतं पश्यति इति चेत् यदा शुक्तिः रजत शुक्तिः रजतस्य आरोपस्य अधिष्ठानभूता अज्ञानेन आव्रियते तदा। अभिप्रायः एवमस्ति, शुक्तिः शुक्तित्वेन रूपेण नैव अवगम्यते। शुक्तेः आवरणम् अज्ञानेन क्रियते।
यदा शुक्तेः आवरणम् अज्ञानेन क्रियते तदानीं शुक्तिकायां रजतस्य विक्षेपः भवितुम् अर्हति, रजतस्य उत्पत्तिः भवितुम् अर्हति। यावत् पर्यन्तं शुक्तेः आवरणं नास्ति, शुक्तिका अधिष्ठानं शुक्तिकायाः आवरणं नास्ति, तावत् पर्यन्तं रजतं तत्र द्रष्टुं न शक्यते। अतः शुक्तिकायाः आवरणम् अवश्यं वक्तव्यम्। एवमेव अविद्या चैतन्यम् आवृणोति, ततः अनन्तरं चैतन्ये प्रपंचं विक्षिपति इति अग्रे प्रक्रिया निरूप्यते। एवं प्रक्रिया निरूपणीया चेत् अवश्यं चैतन्यस्य आवरणम् अभ्युपगन्तव्यम्। अतः चैतन्यम् एव आव्रियते इति अस्माभिः स्वीक्रियते। तदेव अत्र कथितमस्ति, अधिष्ठानावरणम् अन्तरेण विक्षेपानुपपत्तेश्च। इदानीं पङ्क्तिं पुनः सम्पूर्णतया पठामि। तत्र चक्षुषः एव आवरणे अङ्गुलेः अपि अभानप्रसङ्गात् अधिष्ठानावरणम् अन्तरेण विक्षेपानुपपत्तेश्च। इदानीम् आवरणं तु जातम्, अग्रे किं भवति कथ्यते। ततः सा अविद्या पूर्व संस्कार जीव कर्म प्रयुक्ता सती निखिल जगदाकारेण परिणमते। सा परिणमते इति अन्वयः। सा अविद्या प्रपंचाकारेण परिणमते। प्रपंचाकारेण परिणमते इत्यस्य कः अभिप्रायः? यथा मृत्तिका घटरूपेण परिणमते, एवमेव अविद्या अपि जगद्रूपेण परिणमते। तत्र किंचित् प्रतिकारणं न, सर्वं कार्यं प्रत्यपि कारणम् इति बोधयितुं निखिल जगदाकारेण इति कथनं कुर्वन्ति। तथा च निखिल जगदाकारेण परिणमते इयम् अविद्या इति अर्थः सिद्धः। अविद्यायाः सहकारी कारणं किमपि अस्ति वा इति चेत् तत्र अस्ति इति कथयन्ति। पूर्व संस्कार जीव कर्म प्रयुक्ता सती इत्यनेन सहकारी कारणम् इदं। पूर्व संस्कारः प्रथमं सहकारी कारणं भवति। पूर्व संस्कारः पूर्व कल्पीयः संस्कारः इति अभिप्रायः। अनन्तरं जीवकर्म, जीवानां कर्म इत्यनेन अदृष्टम् इह विवक्षितं वर्तते। तथा च जीवानां यत् अदृष्टं वर्तते तदपि इह अविद्यायाः सहकारी कारणं भवति। एवं सहकारी कारणत्वेन अविद्या अवश्यम् न सहकारी कारणत्वेन संस्कारः जीव अदृष्टं सर्वम् अवश्यम् अभ्युपेयम्। तदानीमेव वैचित्र्यम् उपपादयितुं शक्यते। कस्यचित् सुखं भवति, कस्यचित् दुःखं भवति। अत्र कारणं किम् इति चेत् प्राणिनां कर्म एव कारणम् इति वक्तव्यम्। अविद्या तु सर्वेषां कृते समाना, अतः समानरूपेण एव सर्वेषां कृते प्रपञ्चः स्यात्। परन्तु तथा नास्ति। किमर्थं तथा नास्ति? तत्र सहकारी कारणं यद्वर्तते जीव अदृष्टं तत्तु अन्यदन्यदेव। तथा च जीव अदृष्टानुसारेण सर्वेषां कृते शरीरादिप्राप्तिः भवति, सुख दुःखादिप्राप्तिः भवति। अतः अवश्यं सहकारी कारणत्वेन अदृष्टं संस्कारः च स्वीकर्तव्यः। पंक्तिं पठामि। ततः सा पूर्व संस्कार जीव कर्म प्रयुक्ता सती निखिल जगदाकारेण परिणमते। अग्रे सा च स्वगत चिदाभासद्वारा चित्तादात्म्यापन्ना इति तत्कार्यम् अपि सर्वम् आभासद्वारा चित् अनुस्यूतम् एव। तथा च
चैतन्यस्य दीपवत् स्वसंबद्ध सर्वावभासकत्वात् जगदुपादान चैतन्यं प्रमाणापेक्षम् अंतरेण एव सर्वदा सर्वं भासयत् सर्वज्ञं भवति तेन तत्र न मानमेयादि व्यवस्था। एतावत् पर्यन्तं यत् पठितं तस्य अर्थः अवगन्तव्यः अस्ति। मानमेयादि व्यवस्था उपपादनीया इति एतदर्थम् अग्रिमग्रन्थः आरब्धः अस्ति। मानमेय व्यवस्था इत्यत्र अस्माभिः प्रागेव उक्तमस्ति केनचित् पुरुषेण कदाचित् कश्चन विषयः अवगम्यते इत्यादि व्यवस्था मानमेयादि व्यवस्था इत्यनेन विवक्षिता आसीत्। इयं या व्यवस्था वर्तते सा व्यवस्था केवलं जीवे एव ईश्वरे तु नास्ति। ईश्वरः तावत् सर्वदा सर्वं विषयं प्रकाशयन् अस्ति, सर्वदा सर्वं विषयं प्रकाशयन् सर्वज्ञः भवति। इदानीं जीवः सर्वं विषयं न प्रकाशयति, ईश्वरः सर्वं विषयं प्रकाशयति इत्यस्य कः अर्थः इति वक्तव्यं। यथा दीपः स्वसंबद्धं पदार्थं प्रकाशयति एवमेव चैतन्यम् अपि स्वसंबद्धं पदार्थं प्रकाशयति। दीपः प्रज्वालितः अस्ति, इदानीं मां प्रकाशयति दीपः। किमर्थं? दीपेन सह अहं सम्बद्धः अस्मि। एवमेव ईश्वर चैतन्यमपि, ईश्वरः इति मास्तु, चैतन्यम् अपि स्वसंबद्धं सर्वं पदार्थं प्रकाशयति। ईश्वरेण किं किं संबद्धम् इति चेत् ईश्वरेण सर्वः अपि पदार्थः संबद्धः अस्ति। प्रथमं विवरणमतानुसारेण सम्बन्धः कथमस्ति इति वदामि, तदानीं सुलभतया अवगम्यते। ततः अनन्तरं पङ्क्तियोजनार्थम् आभासवादम् आश्रित्यापि अवगन्तव्यमस्ति, तदपि वदामि, तदनन्तरम् अवगन्तुं शक्नुवन्ति। पश्यन्तु, अज्ञानस्य आश्रयः वर्तते ईश्वर चैतन्यम्। अज्ञानं तादात्म्येन ईश्वरे वर्तते। यत् कार्यम् उत्पद्यते तत् कार्यं तादात्म्येन अविद्यायाम् उत्पद्यते, अज्ञाने वा उत्पद्यते। तथा च अज्ञानम् ईश्वरे तादात्म्येन वर्तते इति कृत्वा अज्ञान कार्यम् अपि ईश्वरे तादात्म्येन वर्तते। अज्ञान कार्यं सर्वं ईश्वरेण संबद्धम् अस्ति। इदं सुलभतया अवगम्यते इति कृत्वा प्रथमं निरूपितम्। इतः परम् आभासवादम् आश्रित्य अपि इदं निरूपणीयम् अस्ति, तद् निरूपयामि। चित् शुद्धचित् बिंबस्थाने वर्तते, तस्य शुद्धचितः प्रतिबिंबः अज्ञाने प्रतिबिंबः ईश्वर चैतन्यम् इति उच्यते। प्रतिबिंबः इति पदप्रयोगः आभासवादे न क्रियते, चिदाभासः इति प्रयोगः क्रियते। आभासः नाम प्रतिबिंबः इत्येव अर्थः। इतः परम् अहम् आभास शब्दस्य एव प्रयोगं करोमि। चितः अज्ञाने यः आभासः वर्तते सः चिदाभासः ईश्वर चैतन्यम् इति उच्यते। तत्र तादात्म्येन वर्तते अविद्या। इदं यत् अयं यः आभासः वर्तते सः आभासः चिता भिन्नतया न अवगम्यते। प्रतिबिंबः बिंबात् भेदेन न गृह्यते इति अर्थः। तथा च बिंबात् भेदेन न गृह्यते चित् इत्यतः चिदाभासे तादात्म्येन विद्यमाना अविद्या अपि चिति
तादात्म्येन वर्तते इति वक्तुं शक्यते। एवमेव अविद्यायाः यत् कार्यं वर्तते तदपि चिदाभासद्वारा एव चिति अनुस्यूतम् इति वक्तुं शक्यते। पुनः वदामि, अज्ञाने यः चिदाभासः सः ईश्वरः, तच्च अज्ञानं चिदाभास तादात्म्यापन्नं वर्तते। चिदाभासः तावत् चिता विविक्ततया भिन्नतया न अवगम्यते। अतः चिदपि आभास तादात्म्यापन्नम् इति वक्तुं शक्यते। एवञ्च अज्ञानम् अपि चिदाभास तादात्म्यवत्वात् चित्तादात्म्यापन्नम् इति वक्तुं शक्यते। एवमेव चित अज्ञानस्य कार्यं यद्वर्तते तदपि चिदाभासद्वारा चित्तादात्म्यापन्नम्। एतावत् किमर्थं निरूप्यमाणमस्ति इति कदाचित् प्रश्नः भवेत्। चैतन्यम् एव सर्वेषां प्रकाशकम्। चैतन्यं कदा प्रकाशयितुं शक्नोति इत्युक्ते यदा तेन सह सम्बन्धः अस्ति विषयस्य तदानीमेव। इदानीं चैतन्यस्य विषयेण सह सम्बन्धः वक्तव्यः अस्ति इति स्थितिः। तत्रापि ईश्वर चैतन्येन सह ईश्वर चैतन्यस्य विषयेण सह सम्बन्धः वक्तव्यः इति स्थितिः। तदर्थम् एतावान् प्रयासः कृतः। विवरणमते तु क्लेशः एव नास्ति। बिम्बस्थानीयम् ईश्वर चैतन्यं, तत्र तादात्म्येन वर्तते अविद्या, अविद्या कार्यम् अपि तादात्म्येन वर्तते। तथा च ईश्वरेण सम्बद्धं सर्वम् अविद्या कार्यम् इति सुलभतया निरूपयितुं शक्यते। आभासवादे अयं क्रमः तु आश्रयणीयः भवति। तथा च ईश्वर चैतन्यं यद्वर्तते तत् सर्वैः पदार्थैः सह सम्बद्धम् अस्ति। सर्वैः पदार्थैः सम्बद्धम् अस्ति इति कृत्वा सर्वं पदार्थं प्रकाशयति। सर्वेषां पदार्थानां प्रकाशनार्थं प्रमाणस्य अपेक्षा नास्ति। प्रमाणस्य अपेक्षा किमर्थं नास्ति? स्वयमेव सर्वैः सह सम्बद्धं खलु। तथा च सर्वः अपि पदार्थः ईश्वरे तादात्म्येन अस्ति इति कृत्वा सर्वेषां पदार्थानां प्रकाशनं प्रमाणं विना एव ईश्वरः करोति। जगदुपादानभूतः ईश्वरः करोति इत्यपि वक्तुं शक्यते। एवञ्च ईश्वरः प्रमाणं विना एव सर्वं सर्वदा प्रकाशयति इति कथनात् ईश्वरः सर्वज्ञः इति सिद्ध्यति। एतावदेव न, तस्मिन् प्रमाणकल्प मानमेयादि व्यवस्था अपि कल्पनीया नास्ति इति सिद्ध्यति। मानमेयादि व्यवस्था नाम तत्प्रयुक्ता प्रतिकर्म व्यवस्था एव विवक्षिता अस्ति। एतेन पुरुषेण अस्मिन् काले अयं विषयः ज्ञायते इत्यादि व्यवस्था तु ईश्वरे जीवे यथा क्रियते तद्वत् ईश्वरे कर्तव्या नास्ति। अतः प्रतिकर्म व्यवस्था ईश्वरे नास्ति, अथवा मानमेयादि व्यवस्था ईश्वरे नास्ति। पंक्तयः योज्यन्ते, पश्यन्तु। सा च स्वगत चिदाभासद्वारा इत्यस्य चिदाभास तादात्म्यवत्वात् इति अर्थः। चिदाभासद्वारा चिदाभास तादात्म्यवत्वात् चित्तादात्म्यापन्ना इति हेतोः इति तत्कार्यम् अपि अविद्या कार्यम् अपि सर्वम् आभासद्वारा चिदनुस्यूतम् एव। सर्वम् अपि कार्यं तादात्म्येन चिदि वर्तते इति एतावानेव तात्पर्यतः विवक्षितः अर्थः।
तथा च चैतन्यस्य दीपवत् स्वसंबद्ध सर्वावभासकत्वात् जगदुपादान चैतन्यं प्रमाणापेक्षम् अंतरेण एव सर्वदा सर्वं भासयत् सर्वज्ञं भवति। अग्रे तेन तेन सर्वं प्रकाशयति प्रमाणं विना एव इति एतेन निरूपणेन तत्र ईश्वर चैतन्ये न मानमेयादिव्यवस्था ईश्वरे नास्ति, किन्तु जीवे एव मानमेयादिव्यवस्था। कुतः? तस्य बुद्ध्यवच्छिन्नत्वेन परिच्छिन्नत्वात्। पश्यन्तु, ईश्वरः सर्वेण सह सम्बद्धः अस्ति इति कृत्वा सर्वं विषयं प्रकाशयति। जीवस्तु सर्वेण सह सम्बद्धो वा? जीवः सर्वेण सह सम्बद्धः न। कुतः? सः परिच्छिन्नः, अन्तःकरणेन परिच्छिन्नः जीवः घटपटादिना न सम्बद्धः अस्ति। अतः घटपटादिना सम्बन्धाभावात् सर्वदा सर्वं न प्रकाशयति, कदाचिदेव किंचित प्रकाशयति इति व्यवस्था जीवे कल्पनीया अस्ति इति अभिप्रायः। पश्यन्तु, किन्तु जीवे तस्य बुद्ध्यवच्छिन्नत्वेन, बुद्धिः अंतःकरणम्, अंतःकरणावच्छिन्नत्वेन परिच्छिन्नत्वात् सः जीवः परिच्छिन्नः। अग्रे तेन अभिव्यक्ति योग्येन येन अंतःकरणेन यदा यत् संबद्धं भवति तदेव तदा तदवच्छिन्नः जीवः अनुभवति इति न सांकर्य प्रसंगः। पंक्तिः सुलभा इति प्रतिभाति, परन्तु एतस्याः पंक्तेः अवगमात् प्राक् केचन अंशाः अवश्यम् अवधेयाः भवन्ति। तद् निरूपयामि आदौ। न्यायमते प्रत्यक्ष प्रक्रिया सुलभा अस्ति। आत्मा मनसा संबध्यते, मनः इन्द्रियेण, इन्द्रियम् अर्थेन, ततः प्रत्यक्षम् इति ते कथयन्ति। तावता एव प्रत्यक्ष प्रक्रिया तेषाम् उपपादिता भवति। परन्तु अस्माकं तथा नास्ति। अस्माभिः किमुक्तमस्ति? चैतन्यं स्वसंबद्धं विषयं प्रकाशयति इति उक्तमस्ति। चैतन्यं येन विषयेण संबद्धं भवति सः विषयः प्रकाशितः भवति इति तस्यार्थः। प्रकृते जीवः अंतःकरणेन परिच्छिन्नः वर्तते। सः कुत्र अस्ति? देहे एव अस्ति। तस्य घटादि प्रकाशः अपेक्षितः चेत् अथवा तेन घटादिकं प्रकाशनीयं चेत् जीवचैतन्यस्य बहिः गमनं वक्तव्यं, घटादिना सम्बन्धः अपि वक्तव्यः इति स्थितिः। तदर्थं काचित् प्रक्रिया कल्प्यते। का प्रक्रिया इति चेत्, यदा चक्षुः घटादिदेशं प्रति गच्छति तदानीं गोलकद्वारा एव, इदं गोलकमस्ति खलु, तेन गोलकेन एव, गोलकद्वारा इति वा, गोलकद्वारा एव अंतःकरणम् अपि बहिः निर्गच्छति इति स्थितिः। अंतःकरणं बहिः यदा गच्छति तदानीं अंतःकरण देशं गच्छति तदानीं जीवः अपि विषयदेशं गच्छति इति अर्थः सिद्धो भवति। घटः पुरतः वर्तते, यदा चक्षुषा सम्बन्धः तदानीम् अंतःकरणम् अपि तत्र गच्छति। अंतःकरणं गतम् इति कृत्वा अंतःकरणावच्छिन्नः जीवः अपि गतः इव। इदानीं किं जातम्? अंतःकरणावच्छिन्नः जीवः विषये अपि अस्ति, विषयेण सह सम्बद्धः अस्ति। विषयेण सह सम्बद्धः अस्ति इति कृत्वा विषयं प्रकाशयति। अत्र इदम् अवगन्तव्यम् अस्ति, यदा अंतःकरणं बहिः गच्छति तदा देहे नास्ति इति नाभिप्रायः। देहे अपि अस्ति,
बहिः विषये अपि अस्ति इति अपेक्षा अस्ति। तथा च अन्तःकरणं देहे विद्यमानं सदेव बहिरपि गच्छति। अन्तःकरणावच्छिन्नः जीवः अपि बहिर्गतः इव भवति। तदानीं सः घटादिना सम्बद्धो भवति। घटादिना सम्बद्धः इति कृत्वा घटादिकं विषयं प्रकाशते। इत्येवं रूपेण प्रक्रिया कल्पनीया भवति। इयं प्रक्रिया अवगता चेत् इतः परम् अत्र इदं पंक्ति समन्वयं करोमि। यदि कदाचित् नूतनाः बहवः छात्राः सन्ति इति कृत्वा नावगच्छेयुः, अतः नावगतं चेत् सन्देशं स्थापयन्तु, अहं पुनः प्रक्रियां निरूपयामि यदि बहूनां नावगतमस्ति। अन्यथा तु अहम् अग्रे गच्छामि, पङ्क्तिं तु पठामि। तेन तेन चिदभिव्यक्ति योग्येन इति अन्वयः न कर्तव्यः। तेन इति प्रथमं पठनीयं। तेन चिदभिव्यक्ति योग्येन येन अन्तःकरणेन यदा यत् सम्बद्धं भवति तदेव तदा तदवच्छिन्नः जीवः अनुभवति इति न साङ्कर्य प्रसङ्गः। चिदभिव्यक्ति योग्येन इत्यंशं तु पश्चात् पुनः पाठयामि, तदानीम् अवगम्यते। चिदभिव्यक्ति योग्यता अंतःकरणे अस्ति इति एतावद् अवगच्छामः। अर्थं तु पश्चात् अवगच्छामः। येन अंतःकरणेन यदा यत् सम्बद्धं भवति, येन अंतःकरणेन इत्यस्य चैत्रादि अंतःकरणेन इति अर्थं स्वीकुर्मः। येन येन चैत्रमैत्रीय अंतःकरणेन यदा यदा नाम प्रमाण समवधान दशायाम इति अर्थः। प्रमाण समवधान दशायाम यत् संबद्धं भवति, यत् अविद्या कार्यं संबद्धं भवति तदेव तदेव इति तत् शब्दः इदानीं द्वितीयायाम् अस्ति। तदेव अविद्या कार्यं तदा प्रमाण समवधान दशायां तदवच्छिन्नः जीवः अनुभवति। तेन अंतःकरणेन अवच्छिन्नः जीवः अनुभवति इति अर्थः। क्षणं पुनः समन्वयं कृत्वा प्रदर्शयामि। पुनः पश्यन्तु। येन चैत्र मैत्रेयेण अंतःकरणेन यदा प्रमाण समवधान दशायां यत् अविद्या कार्यं संबद्धं भवति तदा तदेव अविद्या कार्यं तदा तदवच्छिन्नः जीवः अनुभवति। तेन अंतःकरणेन अवच्छिन्नः यः जीवः सः अनुभवति इति पंक्तिः अवगम्यते एव। एवं किमर्थं कथितम् इति अवगमनार्थं मया उक्ता प्रक्रिया अवधेया भवति। चक्षुरादिद्वारा अंतःकरणं बहिः निर्गतं। यदा अंतःकरणं बहिः निर्गतं तदानीम् अंतःकरणावच्छिन्नः जीवः अपि बहिर्निर्गतः इव। तथा च अंतःकरणावच्छिन्नः जीवः घटादिना सम्बद्धः इति कृत्वा सः घटादिकम् अनुभवति इति व्यवस्था। तेन न सांकर्य प्रसंगः, सांकर्यं न भवति, अन्येन दृष्टं मया अनुभूयेत इत्यादि रूपेण सांकर्यं न भवति। एवमत्र प्रक्रिया। अत्र मया सारल्येन कथनं कृतं, परन्तु अत्र अधिका प्रक्रिया कल्पनीया अस्ति। तां प्रक्रियाम् अत्र आचार्याः स्वयमेव निरूपयन्ति। तत् पश्यामः। प्रथमम् अंतःकरणस्य स्वरूपं किम् इति वदन्ति। शरीरमध्ये स्थितः सर्वशरीरव्यापकः सत्त्वप्राधान्येन सूक्ष्म पंचभूतारब्धः अंतःकरणाख्यः अविद्याविवर्तः दर्पणादिवत् अतिस्वच्छः नेत्रादिद्वारा निर्गत्य योग्यान् घटादीन् विषयान् व्याप्य तत्तदाकारो भवति धृतताम्रादिवत्। अंतःकरणं कीदृशम् इति निरूपितमस्ति। अंतःकरणं किं कार्यं करोति इति च निरूपितम् अस्ति। शरीरमध्ये स्थितम् इदम् अंतःकरणं शरीरे वर्तते इति अभिप्रायः। सर्वं शरीरं व्याप्य तिष्ठति।
शरीरस्य कस्मिंश्चित् भागे इदम् अन्तःकरणमस्ति इति नैव चिन्तनीयम्। सर्वं शरीरं व्याप्य तिष्ठति। इदं यत् शरीरमस्ति तत् शरीरं सर्वांशेन व्याप्य तिष्ठति इति अभिप्रायः। इदम् अन्तःकरणं कथम् उत्पन्नम् इत्यत्र अस्माभिः वेदान्तसारे एव पठितं भवति। पंच अपंचीकृतानि भूतानि आदौ उत्पद्यन्ते आकाशादिक्रमेण। तेषु भूतेषु सत्वगुणः, रजोगुणः, तमोगुणः इति गुणत्रयम् अपि भवति। सत्वांशयुक्तैः पंचभूतैः मिलितैः इदम् अंतःकरणम् उत्पद्यते। सामान्यतया अर्थः वक्तव्यः चेत् पंचभूतानि मिलित्वा, सत्वयुक्तानि पंचभूतानि मिलित्वा इदम् अंतःकरणम् उत्पादयन्ति इति। तथा च सत्वप्रधानैः अपंचीकृतैः भूतैः अंतःकरणम् उत्पद्यते इति अर्थः सिद्धो भवति। अयम् अंतःकरणाख्यः यः पदार्थः वर्तते सः अविद्यायाः परिणामरूपः। ग्रन्थकाराः अविद्याविवर्तः इति लेखनं कुर्वन्ति। अविद्याविवर्तः इत्यस्यापि अविद्यापरिणामः इत्येव अर्थः। प्राचीनेषु ग्रन्थेषु विवर्तः, परिणामः इत्यादिषु कदाचित् व्यत्ययः दृश्यते। तत्र अस्माभिः समन्वयवेलायां योग्यतानुसारेण समन्वयः अस्माभिः कर्तव्यः। आधुनिकभाषायां तु वयं परिणामः इत्येव वदामः। विवर्तः इति कथनं तु अन्यस्मिन् स्थले एव, तत् पुनः अन्यत्र कदाचित् द्रष्टुं शक्यते। प्रकृते अविद्यायाः परिणामः अयम् अन्तःकरणाख्यः भागः। किंच अयम् अंतःकरणाख्यः भागः दर्पणादिवत् अतिस्वच्छः। दर्पणादिवत् अतिस्वच्छः इत्यस्य यथा दर्पणादिकं सन्निधिमात्रेण एव प्रतिबिम्बं गृह्णाति, एवमेव अयमपि पदार्थः सन्निधिमात्रेण एव चैतन्यप्रतिबिम्बं गृह्णाति। अतः अयम् अतिस्वच्छः इति कथ्यते। एतादृशः यः भागः वर्तते सः नेत्रादिद्वारा बहिः गच्छति। नेत्रादिद्वारा बहिः गत्वा घटादीन् विषयान् व्याप्नोति। घटादीन् विषयान् व्याप्नोति इति कथितं। तत्र किञ्चित् नियामकं किमपि अस्ति वा? कं विषयं व्याप्नोति, कं विषयं न व्याप्नोति इत्यत्र इति चेत् इन्द्रियस्य योग्यः यः विषयः तं विषयम् एव अंतःकरणं व्याप्नोति। इन्द्रियस्य यः योग्यः विषयः न तं विषयं तु न व्याप्नोति इति तत्र व्यवस्था। तथा च इन्द्रिययोग्यान् विषयान् अंतःकरणं व्याप्नोति। अंतःकरणं व्याप्य ततः अनन्तरं विषयाकारेण परिणमते। विषयाकारेण परिणमते इति अंशं निरूपयामि विस्तृतरूपेण, परन्तु सद्यः एतावद् अवगच्छामः। विषयाकारेण परिणमते इति एतावद् अवगच्छामः। उदाहरणम् अत्र दत्तमस्ति धृतताम्रादिवत् इति। धृतताम्रादिवत् इत्यस्य यथा मूषापात्रे, मूषापात्रं नाम यत्र सुवर्णादिकं स्थाप्यते तस्य आकृति संपादनार्थं तादृशं पात्रं। मूषापात्रं यद्भवति तत्र धृतताम्रं स्थाप्यते। उष्णीकृतं ताम्रं स्थाप्यते। धृतस्य यः आकारः भवति, न मूषायाः यः आकारः भवति, मूषापात्रस्य यः आकारः भवति, सः एव आकारः ताम्रस्यापि भवति। एवमेव इदम् अंतःकरणम् अपि घटादि विषयदेशं प्राप्य घटादि आकारः भवति। घटादि आकारः इत्यस्य अर्थः सद्यः न कथितः अस्ति, कथयामि। घटादि आकारः भवति इति। पंक्तिं पठामि, पश्यन्तु। एकैकः अंशः अपि सम्यक् अवधेयः अस्ति। एकैकस्य विशेषणस्यापि प्रयोजनम् अस्ति, अग्रे अवगम्यते।
शरीर मध्ये स्थितः सर्वशरीर व्यापकः सत्व प्राधान्येन सूक्ष्म पंचभूतारब्धः अंतःकरणाख्यः अविद्या विवर्तः दर्पणादिवत अतिस्वच्छः नेत्रादिद्वारा निर्गत्य योग्यान् घटादीन् विषयान् व्याप्य तत्तदाकारो भवति धृतताम्रादिवत्। इदानीम् एकः अंशः वक्तव्यः अस्ति, तत्तदाकारो भवति इत्यस्य कः अभिप्रायः इति। तत्तदाकारो भवति इत्यस्य तत्तद्विषयकः भवति इति अभिप्रायः। यदा अंतःकरणं विषयदेशं प्रति गच्छति तदानीम् अंतःकरणस्य एकं कार्यं भवति, तदेव कार्यं परिणामः इति पदेन कथ्यते, तदेव कार्यं वृत्तिः इति पदेन कथ्यते। पुनः कथयामि, अंतःकरणं यदा विषयदेशं प्रति गच्छति तदानीम् अंतःकरणस्य परिणामः कश्चन जायते, सः परिणामः वृत्तिः इति पदेन कथ्यते। सा वृत्तिः घटादिकं विषयीकरोति, अतः घटादि आकारेण परिणमते इति अन्येषु ग्रन्थेषु वयं पठामः। तत्तदाकारो भवति इत्यस्यापि सः एव अर्थः घटाद्याकारः भवति, अथवा घटाद्याकारेण सः परिणमते। अस्य सामान्यतया अर्थः वक्तव्यः चेत् घटादिकं विषयीकरोति, तादृशः कश्चन परिणामः अंतःकरणस्य जायते इति। अग्रे कश्चित् प्रश्नः क्रियते, यदा अहं सूर्यमण्डलं पश्यामि तदा सूर्यमण्डलपर्यन्तं कथम् अंतःकरणं गन्तुं शक्नोति इति। तदानीम् उत्तरमुच्यते, तस्य च सौरालोकादिवत् झटित्येव संकोच विकासौ उपपद्येते। अस्य अंतःकरणस्य संकोचः विकासः च उपपद्यते। कथमिव? सौरालोकवत्, सौरालोकस्य झटित्येव संकोचः भवति, झटित्येव विकासः भवति। तद्वदेव अस्य अंतःकरणस्यापि झटित्येव विकासः भवितुमर्हति, नेत्रनिमीलने सति झटित्येव संकोचः भवितुमर्हति। इदं सर्वं फलबलात् अस्माभिः कल्प्यते, कार्यं दृष्ट्वा कल्प्यते। इतः परम् अपरः प्रश्नः, न्यायमते तावत् युगपत् ज्ञानानुत्पत्तिः मनसो लिंगम् इति एकं सूत्रम् उपलभ्यते। आचार्यैः गौतम महर्षिभिः प्रणीतम् इदं सूत्रम्। तत्र सूत्र व्याख्यान वेलायां सूत्र कश्चन अर्थः सिद्धः भवति, अंतःकरणम् अथवा मनः अणुपरिमाणम् इति। सः अर्थः कथं सिद्धः इति अपरः विचारः भवतु। मनसः अणुपरिमाणत्वं न्यायमते अभ्युपगतम् अस्ति, तत्सूत्रकथनवेलायामेव आगतमस्ति। तथा च अंतःकरणम् अपि इदानीं अंतःकरणम् इति पदेन च भवद्भिः मनः एव उच्यते। तच्च मनः अणुपरिमाणम्, अणुपरिमाणकस्य मनसः कथं संकोचः, कथं विकासः च इति। तदानीं वेदान्तिभिः कथ्यते, अस्माभिः मनसः अणुत्वं नैव अभ्युपगम्यते। किमर्थं मनसः अणुत्वं नास्ति? यतः मनः उत्पद्यते, किंच मनः द्रव्यं, यत्र उत्पत्तिमत्वे सति द्रव्यत्वं भवति तत्र अवश्यं अणुत्वं भवितुं नार्हति। अतः मनः न अणु। एवंच
अणुपदार्थः न मनः इति सिद्धम्। एतत् अंशं मनसि स्थापयित्वा अग्रिमां पङ्क्तिं पठामः। स च सावयवत्वात् परिणममानः देहाभ्यन्तरे घटादौ च सम्यक् व्याप्य देहघटयोः मध्ये अपि चक्षुर्वत् अविच्छिन्नः अपि अवतिष्ठते। इदम् अंतःकरणं सावयवम् इति उक्तम्। सावयवम् इदम् अंतःकरणं देहे अपि तिष्ठति, विषये अपि तिष्ठति, देह विषययोर्मध्ये अविच्छिन्न रूपेण च तिष्ठति। इदानीम् अंतःकरणं स्थानत्रये स्थितम् इति जातम्। देहे अपि अस्ति, देह विषययोः मध्ये अपि अस्ति इति जातम्, विषये अपि अस्ति इति जातम्। अत्र देह विषययोर्मध्ये अविच्छिन्नतया तिष्ठति इति अत्र उदाहरणं दत्तं चक्षुर्वत् इति। चक्षुः यथा अविच्छिन्नं देह विषययोर्मध्ये अविच्छिन्नं तिष्ठति, तद्वदेव इदम् अपि अंतःकरणं देहे विषये च अविच्छिन्नं सत् तिष्ठति इति अभिप्रायः। पंक्तिं पठामि। किमपि जातम्, अन्म्यूट् कृतं प्रायः केनचित्। श्रूयते? श्रूयते श्रूयते। अग्रे अनुवर्तयामः तर्हि। स च सावयवत्वात् परिणममानः देहाभ्यन्तरे घटादौ, देहे देहस्य अन्तः, घटादौ च घटादिविषये च सम्यक् व्याप्य समीचीनतया व्याप्य देहघटयोः मध्ये अपि, देहः इति आश्रयः, अनन्तरं विषयः घटादिः, तयोर्मध्ये अपि अंतराले अपि मध्ये अपि चक्षुर्वत् अविच्छिन्नः अपि अवतिष्ठते। चक्षुर्वत् अविच्छिन्नः अवतिष्ठते। इतः परं निरूपणात् प्राक् किञ्चित् प्रक्रिया अवगन्तव्या अस्ति, तद् आदौ निरूपयामि। पश्यन्तु, गतपाठे एव एकः अंशः मया उक्तः अस्ति। सर्वः अपि पदार्थः चैतन्ये चैतन्ये अध्यस्ततया एव उत्पद्यते इति। चैतन्ये यस्मिन् चैतन्ये अध्यस्ततया विषयः उत्पद्यते तच्चैतन्यं विषयावच्छिन्नं चैतन्यम् इति वक्तुं शक्यते। यस्मिन् चैतन्ये विषयः अध्यस्ततया उत्पद्यते तच्चैतन्यं विषयावच्छिन्नं चैतन्यम्। प्रकृते अंतःकरणं यद्वर्तते तत् कस्मिंश्चित् चैतन्ये अध्यस्ततया उत्पद्यते इति च अभ्युपगन्तव्यम्। तत् यद् अंतःकरणावच्छिन्नं चैतन्यं वर्तते तच्चैतन्यं प्रमाता इति पदेन कथ्यते। अग्रे विषयः घटादिः, तच्चैतन्यं यत्र अध्यस्ततया उत्पन्नम् अस्ति तच्चैतन्यं विषयचैतन्यम् इति पदेन कथ्यते। प्रक्रिया अत्र एवमस्ति। अंतःकरणावच्छिन्नं यत् चैतन्यं वर्तते तत् प्रमातृचैतन्यम्। तस्य प्रमातृचैतन्यस्य इदानीं घटादिप्रकाशः अपेक्षितः अस्ति। तदर्थम् इदं प्रमातृचैतन्यं घटादिना सम्बद्धं भवेत्। तदर्थं किं कुर्मः? अंतःकरणं बहिः गच्छति इति अभ्युपगच्छामः। अंतःकरणं बहिः गच्छति, तदानीं भागत्रयं जायते। अंतःकरणस्य एकः भागः देहे विद्यमानः,
द्वितीयः भागः देहघटयोः मध्ये विद्यमानः। तृतीयः भागः विषये विद्यमानः। एवं भागत्रयं जातम्। एतेषां भागानां नाम अपि दातव्यम् अस्ति, तत् नाम अपि दीयते। यः अन्तः यः देहे विद्यमानः अंतःकरण भागः सः कर्ता अहंकारः इति पदेन कथ्यते। देहे विद्यमानः अंतःकरण भागः कर्ता अनन्तरम् अहंकारः इति पदेन कथ्यते। देह घटयोः मध्ये विद्यमानः यः भागः सः भागः वृत्तिः इति पदेन कथ्यते। इदमेव वृत्तिज्ञानम् इति पदेन च कथ्यते। इदानीम् अंतःकरणस्य भागद्वयं जातम्। इतः परम् अपरः भागः अस्ति विषये विद्यमानः भागः। विषये विद्यमानः भागः विषये किंचित् कार्यं संपादयति। किं कार्यम् इति चेत् वक्ष्यमाण प्रकारेण ब्रह्म चैतन्यम् अथवा विषय चैतन्यम् एव प्रमेयम् इदं वक्ष्यते अस्माभिः पश्चात्। विषय चैतन्यं यद् वर्तते तत् चैतन्यम् अज्ञानेन आवृतम् अस्ति। अस्य आवरणस्य निवृत्तिं करोति विषये विद्यमानः तृतीयः अंतःकरणस्य भागः। तथा च विषये ज्ञान कर्मत्वं संपादयति अयं तृतीयः भागः इति अर्थः सिद्ध्यति। ज्ञान कर्मत्वं संपादयति इत्यस्य कः अर्थः? ज्ञान क्रियया यत् फलं जायते तादृश फलाश्रयः। एकं क्षणं वदामि। ज्ञान क्रियया यत् फलं जायते तादृश फलं यत्र अस्ति तत् ज्ञान कर्म इति पदेन कथ्यते। ज्ञानेन किं फलं जायते? आवरण निवृत्ति रूपं फलं जायते। इदं फलं कुत्र अस्ति? विषये अस्ति। इदं फलं केन जातम् इति चेत् विषये विद्यमानेन अंतःकरण भागेन जातम्। तथा च अंतःकरणस्य विषये विद्यमानः यः भागः सः विषयस्य ज्ञानकर्मत्वं संपादयति। प्रक्रिया क्लिष्टा अस्ति इति मया अवगम्यते। एवं प्रक्रिया किमर्थं निरूप्यते इति प्रश्नं तु पार्श्वे स्थापयामः सद्यः। तद्विहाय एव अवगच्छामः इति स्थितिः। पंक्तिं पठित्वा अर्थं योजयन् गच्छामि। पंक्तिं पश्यन्तः गच्छामः। तत्र देहे अंतःकरण भागः अंत अहंकाराख्यः कर्ता इति उच्यते। देहे विद्यमानः यः अंतःकरण भागः सः कर्ता इति पदेन उच्यते। द्वितीयं देह विषय मध्यवृत्ति दंडायमानः तद्भागः वृत्तिज्ञानाख्यः क्रिया इत्युच्यते। देह विषययोर्मध्ये विद्यमानः भागः वृत्तिज्ञानम् इति क्रिया इति च उच्यते। अग्रे विषय व्यापकः तद्भागः अंतःकरणस्य भागः विषये विद्यमानः विषयस्य ज्ञानकर्मत्व संपादकः। विषये ज्ञानकर्मत्व संपादनं नाम आवरण निवृत्ति रूपं फलं संपादयित्वा विषये कर्मत्वं संपादयति इति अभिप्रायः अस्ति। तथा च विषयस्य ज्ञानकर्मत्व संपादकम् अस्य नाम अपि दीयते अभिव्यक्तियोग्यत्वम् इति उच्यते। यः भागः विषये वर्तते सः अभिव्यक्तियोग्यत्वम् इति पदेन कथ्यते। अत्र एकम् उदाहरणं वदामि। तडागे उदकं वर्तते। तदुदकं
कुल्यादि माध्यमेन क्षेत्रं प्रति गच्छति। प्रथमम् उदकं तडागे विद्यमानम् उदकम्, द्वितीयम् उदकं कुल्यात्मना यत् उदकं गच्छति तदुदकम्, तृतीयम् उदकं क्षेत्रे विद्यमानम् उदकम्। एवम् एकम् अपि उदकं त्रिधा विभज्यते। तथैव शरीरे विद्यमानं यत् अंतःकरणं वर्तते तत् अहंकारः इति कथ्यते, कर्ता इति कथ्यते। शरीर विषययोर्मध्ये विद्यमानः यः अंतःकरण भागः सः वृत्तिज्ञानम् इति कथ्यते, प्रमा इति च कथ्यते। विषये विद्यमानः यः अंतःकरण भागः सः अभिव्यक्तियोग्यत्वम् इति पदेन कथ्यते। अग्रे तस्य च त्रिभागस्य अंतःकरणस्य अतिस्वच्छत्वात् चैतन्यं तत्र अभिव्यज्यते। चैतन्यं तेषु भागेषु अभिव्यज्यते, प्रतिबिंबितं भवति इति अर्थः। इतः परं कस्मिन् अंशे अथवा कस्मिन् भागे प्रतिबिंबितस्य चैतन्यस्य किं नाम इति उच्यते। तस्य च अभिव्यक्तस्य चैतन्यस्य एकत्वे अपि अभिव्यञ्जक अंतःकरण भागभेदात् त्रिधा व्यपदेशः भवति। ततः प्राक् एकः अंशः वक्तव्यः आसीत्। अभिव्यञ्जकं त्रयं वर्तते। एकं शरीरे विद्यमानं, मध्ये दण्डायमानः भागः, विषये विद्यमानः भागः इति भागत्रयं वर्तते। वस्तुतः अभिव्यक्तं चैतन्यम् एकमेव, जीवचैतन्यम् एकमेव अस्ति, परन्तु अभिव्यञ्जकम् अंतःकरणम् अन्यत् अन्यत् इति कृत्वा अभिव्यक्तं चैतन्यम् अपि अन्यत् अन्यत् इति व्यवह्रियते। अभिव्यञ्जक भेदात् अभिव्यक्त चैतन्ये अपि भेदः इति अभिप्रायः। पंक्तिं पठामि। तस्य च अभिव्यक्तस्य चैतन्यस्य एकत्वे अपि, अभिव्यक्तं चैतन्यम् एकं चेदपि अभिव्यञ्जकस्य अंतःकरण भाग भेदात् त्रिधा व्यपदेशः भवति। अभिव्यञ्जक अंतःकरण भाग भेदात् त्रिधा व्यपदेशः भवति। अंतःकरणस्य त्रयः भागाः सन्ति, अतः त्रिधा व्यपदेशः भवितुम् अर्हति। कर्तृभागावच्छिन्नः चिदंशः प्रमाता। कर्तृभागावच्छिन्नः नाम देहे विद्यमानः यः अंतःकरण भागः सः कर्तृंशः इति उक्तः। कर्तृभागावच्छिन्नः, तत्र कर्तृभागेन अवच्छिन्नः यः चैतन्यांशः सः प्रमाता इति उच्यते। प्रमाता इत्यस्य प्रमा क्रियाकर्ता इति अभिप्रायः। अग्रे क्रियाभागावच्छिन्न चिदंशः प्रमाणम्। क्रियाभागावच्छिन्नः नाम वृत्तिज्ञानाख्यः क्रियाभागः इति उक्तं खलु, दण्डायमानः भागः, तेन भागेन अवच्छिन्नः यः चिदंशः वर्तते सः प्रमाणम् इति पदेन कथ्यते। अग्रे विषयगतः अभिव्यक्ति योग्यत्व भागावच्छिन्नः चिदंशः प्रमितिः इति। प्रमितिः प्रमा नाम का इत्युक्ते विषये विद्यमानः यः अंतःकरण भागः तेन भागेन अवच्छिन्नं किञ्चित् चैतन्यमस्ति खलु, तच्चैतन्यम्। एवं वदामः, विषयगतः यः अंतःकरणस्य भागः तदवच्छिन्नं चैतन्यं प्रमितिः अथवा प्रमा। एवञ्च विषये विद्यमान भागावच्छिन्नं चैतन्यं प्रमितिः प्रमा इति अर्थः सिद्ध्यति। परिभाषायां यः क्रमः प्रदर्शितः अस्ति ततः ईषद् विलक्षणः क्रमः अत्र प्रदर्शितः भवति। केषाञ्चित् क्लेशः स्यात्, ईषत् सावधानतया अवलोकयामः चेत् अवगम्यते। विषयगतः अभिव्यक्ति योग्यत्व भागावच्छिन्नः चिदंशः प्रमितिः इति। प्रमेयं प्रमायाः विषयः कः इत्युक्ते प्रमेयं तु विषयगतं ब्रह्म चैतन्यम् एव अज्ञातम्। अज्ञातं ब्रह्म, अज्ञान विषयीभूतं ब्रह्म एव प्रमाणस्य
अथवा प्रमायाः विषयः भवति। प्रमेयं तु विषयगतं ब्रह्मचैतन्यम् एव अज्ञातं तदेव ज्ञातं सत् फलं ज्ञातं ब्रह्म प्रयोजनम्। निवृत्तावरणं ब्रह्म इति अर्थः। यस्य ब्रह्मणः आवरणं निवृत्तं तादृश ब्रह्म एव फलं भवति इति अभिप्रायः। अत्र अद्यतनपाठं प्रायः समापयामः। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्।